त्रिपुरारिणे सर्वशक्ति हरे देवी नारायणी नमस्तुते। ପକାଉ ବୋଲେ ପକେଇବ, ଯିଏ ସାଙ୍ଗରେ ପକେଇଲେ ଆଉ ପକେଇବ ପରା ମନୀଷା ପକେଇଲେ ପୂର୍ବ ପାରିବ କି? ସ୍ୱାହା ବୋଲେ ହିଁ କରିବ। ददानंकर पद्माध्यायमालामङ्कमण्डल देवी प्रसिद्ध तु माई ब्रह्मचारिणी नुतमा स्वाहा। सर्वस्वरूपिणं सर्वस्य सर्वशक्ति समन्वित दैवं तैनं देवी दुर्गे देवी नमस्तुते। पिण्डजा प्रवरारूढ चण्डकर्पास्तर्के जूता प्रसादं तनुतेङ्मयं चन्द्रघण्टे तु विश्रुता स्वाहा। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सुरासम्पूर्णं कलशं रुधिराप्लुतमेव च ददनं हस्तपद्माभ्यां कुष्माण्डा शुभदास्तु मे। कुष्माण्ड कुष्माण्डदेव्यां नमः स्वाहा। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सिंहासनगता नित्यं पद्मस्थितं करदुया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी स्वाहा। इदं स्कन्दमाता। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चन्द्रा स्वा चन्द्राया सुजला शार्दूलवरबाला कात्यायनी शुभदत्यं देवी दानवगाते।